गुरुभ्यो नमः हरिः वो ॐ हसन्मुखाय विद्महे प्रेमरूपाय धीमहि तन्नो विरजानन्दः प्रचोदयात् ॐ श्री श्रीकान्तानन्दाय विद्महे गुरुनाथाय धीमहि तन्नो शङ्करलिङ्गः प्रचोदयातु ॐ ವಂದೇಹಂ ವಂದನೀಯಾನಂ ವಂದ್ಯಂ ನಾರಾಯಣಾಶ್ರಮಂ ಶ್ರೀ ರಾಧನ ತತ್ಪರಂ ಅನಾಯಾಸೇನ ಮರಣಂ ವಿನಾಧೈನ್ಯೇನ ಜೀವನ ಹೀಗೆ ಪ್ರತಿಯೊಬ್ಬರೂ ಕೂಡ ಪ್ರತಿದಿನವೂ ದೇವರಲ್ಲಿ ಪ್ರಾರ್ಥಿಸ್ತಾ ಇರ್ತಕ್ಕಂಥದ್ದು ಸರ್ವವಿದಿತ ಶ್ರೀಲಕ್ಷ್ಮೀ ಹೃದಯ ಹಾಗೂ ಶ್ರೀ ನಾರಾಯಣ ಹೃದಯ ಈ ಎರಡೂ ಹೃದಯ ಮಹಾಮಂತ್ರಗಳಿಂದ ಸ್ಥಿರಲಕ್ಷ್ಮಿಯನ್ನು ಪಡೆಯಬಹುದಾಗಿದೆ ದುಡಿಯುವುದು ಮುಖ್ಯ ಅಲ್ಲ ದುಡಿದ ಸಂಪತ್ತು ಅನುಭವಿಸಲು ಸಿಗಬೇಕು ಮತ್ತು ಆ ಸಂಪತ್ತು ಸ್ಥಿರವಾಗಿ ನಮ್ಮಲ್ಲಿರಬೇಕು ಅಂತಕ್ಕಂಥ ಪ್ರಾರ್ಥನೆ ಪ್ರತಿ ಮಂತ್ರದಲ್ಲೂ ಕಂಡು ಬರ್ತಾ ಇದೆ ನಾವೇನಾದರೂ ಹುಟ್ಟುವಾಗ ನಮ್ಮ ಹಣೆಯಲ್ಲಿ ದರಿದ್ರ ರೇಖೆ ಬರೆದಿದ್ರೆ ಅದನ್ನು ಅಳಿಸಿ ಸಕಲ ಸಂಪತ್ತು ನಿನಗೆ ಲಭಿಸಲಿ ಅಂತಕ್ಕಂಥ ಪ್ರಾರ್ಥಿಸುವ ಮಂತ್ರ ಇದೆ ಹೆಜ್ಜೆ ಹೆಜ್ಜೆಗೂ ನಿಧಿದರ್ಶನವನ್ನು ಮಾಡಿಸು ಅಮ್ಮ ಅಂತಕ್ಕಂಥ ಪ್ರಾರ್ಥನೆಯೂ ಇದೆ ಗರ್ಭಿಣಿ ಸ್ತ್ರೀಯರಿಗೆ ಈ ಮಂತ್ರಗಳಿಂದ ತಾಯಿಗೆ ಸಲ್ಲಿಸಿದ ಪರಮಾನ್ನ ಶೇಷವನ್ನು ಕೊಟ್ಟರೆ ಆ ಗರ್ಭದಲ್ಲಿ ಶ್ರೀಪತಿಯೇ ಜನಿಸ್ತಾನೆ ಎಂಬ ಮಂತ್ರವೂ ಕೂಡ ಕಂಡುಬರುತ್ತೆ ಅದು ಸಾಧ್ಯವಿಲ್ಲದಿದ್ದಲ್ಲಿ ಲಕ್ಷ್ಮೀನಾರಾಯಣ ಹೃದಯ ಮಂತ್ರ ಜಪಿತ ತೀರ್ಥವನ್ನು ಕುಡಿದಲ್ಲಿ ಆ ವಂಶದಲ್ಲಿಯೇ ಮಂದಭಾಗ್ಯನು ಜನಿಸುವುದಿಲ್ಲ ಅಂತಕ್ಕಂಥ ಇನ್ನೊಂದು ಮಂತ್ರವೂ ಇದೆ ಅನೇಕ ಮುದ್ರಿತ ಪುಸ್ತಕಗಳಲ್ಲಿ ಇತ್ತೀಚೆಗೆ ಬಂದಿರತಕ್ಕಂಥ ಪುಸ್ತಕಗಳಲ್ಲಿ ಬಹಳ ವಿಧವಾದಂತಹ ನವೀನತೆಗಳು ಕಂಡುಬಂದ ಕಾರಣ ಪ್ರಾಚೀನ ಮೂಲಾಧಾರಗಳನ್ನಿತ್ತು ಶ್ರೀಮಾತಾ ಪ್ರಕಾಶನದ ಕುಸುಮವಾಗಿ ಈ ನಾರಾಯಣ ಹೃದಯವನ್ನು ಅರ್ಪಿಸ್ತಾ ಇದ್ದೀವಿ ಚಿದಂಬರ ಶ್ರೀಚಕ್ರಾಧಿಷ್ಠತೆಯಾದಂಥ ಶ್ರೀ ಕಾಮಾಕ್ಷಿ ಶಾರದಾಂಬೆ ಸಕಲ ಮಾನವರನ್ನು ಲೌಕಿಕ ಆಧ್ಯಾತ್ಮಿಕ ಸಂಪದ್ಯುತ್ತರನ್ನಾಗಿ ಮಾಡಿ ರಕ್ಷಿಸುತ್ತಿರಲಿ ಅಂತ ಹೇಳಿ ಹಾರೈಸುತ್ತೇವೆ ನಾರಾಯಣ ಸ್ಮರಣೆಗಳು ಶ್ರೀ ಶ್ರೀ ನಾರಾಯಣಾಶ್ರಮ ಸ್ವಾಮೀಜಿ ಶ್ರೀ ಕಾಮಾಕ್ಷಿ ಶಾರದಾಪೀಠ ಕೋದಂಡಾಶ್ರಮ ಮಠ ಹೆಬ್ಬೂರು ಅಥ ಶ್ರೀಲಕ್ಷ್ಮೀ ಹೃದಯ ಸ್ತೋತ್ರಂ ಶ್ರೀ ಮಹಾಲಕ್ಷ್ಮ್ಯ ನಮಃ अस्य श्रीलक्ष्मीहृदयस्तोत्रमहामन्त्रस्य भार्ग्रवरुषिः अनुष्टुपादिनाचन्धांसि महालक्ष्मीर्देवता ह्री श्रीम् बीजम् ह्रीम् शक्तिः ऐम् कीलकम् ॐ श्री ह्री ऐ सौम् क्लीं ॐ सौम् शिरसि वार्गवरुषये नमः मुखे अनुष्टुपादि चन्देभ्यो नमः हृदये आध्यादिशीमहालक्ष्म्यै नमः ह्रीं शक्त्यै नमः ऐं कीलकाय नमः श्रीम् करबाह्ययोः करबाह्यपार्श्वयोश्चश्रियायै नमः ॐ श्रीं महालक्ष्म्यै नमः ॐ श्रीं विष्णुवामाङ्कसंस्थितायै नमः ॐ श्रीं श्रीमत्सौभाग्यजनन्यै नमः ॐ श्रीं विज्ञानसम्पत्सुकदायिन्यै नमः ॐ श्रीं समस्तसौभाग्यकर्त्र्यै नमः ॐ श्रीं समस्तभूतान्तरसंस्थितायै नमः अथ ध्यानम् हस्तद्वयेन कमले स्वलीलया, स्वलीलय हारनूपुरसंयुक्ताम् लक्ष्मी देवी विचिन्तये पीतवस्त्राम् सुवर्णाङ्गीम् पद्महस्ताम् गजान्विताम् लक्ष्मीम् ध्यायेत मन्त्रेण स भवेत् पृसुवीपतिः मातुलिङ्गम् गधाम् केटम् पानपात्रम् च नागम् लिङ्गम् च योनिम् च विव्रतीम् रूपमूर्धनी वन्दे लक्ष्मीम् परशिवमयीम् शुद्धजाम्बोनदाभाम् तेजोरूपाम् कनकवसनाम् सर्वभूषोज्ज्वलाङ्गीम् बीजापूरम् कनक कलशम् हेम पद्मे ददानामाध्याम् शक्तिम् सकलजननीमिष्णुवामाङ्कसंस्ताम् श्री ह्री आई श्रीमहालक्ष्मीप्रसादसिद्ध्यर्थे जपे विनियोगः अथा लक्ष्मीहृदयस्तोत्रम् श्रीमत्सौभाग्यजननीम् स्तौमी लक्ष्मीं सनातनीम् सर्वकामफलावाप्ती सादनेकसुकावहा स्मरामि नित्यम् देवेशी त्वया प्रेरितमानसः त्वदाज्ञाम् शिरस धृत्वा भजामि परमेश्वरीम् समस्त सम्पत्सु कदाम् महाशियम् समस्त सौभाग्यकरीम् महाशियम् समस्त कल्याणकरीम् महाशियम् भजाम्यहम् ज्ञानकरीम् महाशियम् विज्ञानसम्पत्सु कदाम् सनातनीमि चित्र मनोहराम् अनन्तसौभाग्यसुखप्रदायिनीम् नमाम्यहम् भूतिकरीम् हरिप्रियाम् समस्तभूतान्तरसंस्थिता त्वम् स्वमस्तभूतेश्वरि विश्वरूपे तन्नास्ति यत्यद्व्यतिरिक्तवस्तु त्वत्पादपद्मम् प्रणमाम्यहम्श्रीः दारिद्र्यदुःखौ गतमोपहन्त्री त्वत्पादपद्मम् मयि सन्निधत्वा दीनार्तिविच्छेधनहेतुभूत्यै कृपाकटक्षैरविशिञ्चमाश्रीः अम्ब प्रसीद करुणा सुदयाद्रदृष्ट्या मा त्वत्कृपा द्रविण गेहमिमम् कुरुष्व आलोकया प्रणत हृद्गत शोक हन्त्री त्वत्पाद पद्मयुगलम् शान्त्यै नमोऽस्तु शरणागत रक्षणायै कान्त्यै नमोऽस्तु कमनीय गुणाश्रयायै क्षान्त्यै नमोऽस्तु दुरितक्षयकारणायै धात्र्यै नमोऽस्तु धन धान्यसंवृद्धिदायै शक्त्यै नमोऽस्तु शिशेखर संस्तुतायै रत्नै नमोऽस्तु रजनीकर सोदरायै भक्त्यै नमोऽस्तु भवसागरतारकायै मत्यै नमोऽस्तु मधुसूदन वल्लभायै लक्ष्मै नमोऽस्तु शुभलक्षणलक्षितायै सिद्ध्यै नमोऽस्तु सुरसुद्धसुपूजितायै दृत्यै नमोऽस्तु अमितुर्गतिबञ्जनायै गत्यै नमोऽस्तु वरसद्गतिदायिकायै देव्यै नमोऽस्तु दिवि देवगणार्चितायै भूत्यै नमोऽस्तु भुवनार्तिविनाशनायै धान्त्यै नमोऽस्तु धरणीधरवल्लभायै पुष्टे नमोऽस्तु पुरुषोत्तमवल्लभायै सुतीव्रधारिद्रविदुःखन्त्रे नमोऽस्तु ते सर्वभयापहन्त्रे श्रीविष्णुवक्षस्थल नमो नमः सर्वविभूतिधायै जयतु जयतु लक्ष्मीर्लक्षणालङ्कृताङ्गी जयतु जयतु पद्मा जयतु जयतु विद्या विष्णु मामाङ्क जयतु जयतु सम्यक् सर्व जयतु जयतु देवी देव सङ्घापि पूज्या जयतु जयतु भद्रा भार्गविभाग्य रूपा जयतु जयतु नित्या निर्मल ज्ञानवेद्या जयतु जयतु सत्या सर्वभूतान्तरस्ता जयतु जयतु रम्या रत्न जयतु जयतु शुद्धा शुद्धजाम्बूनदाभा जयतु जयतु कान्ता कान्ति मद्भासिताङ्गी जयतु जयतु शान्ता शीघ्रमागच्छ सौम्ये यस्याः कलायाः कमलोद्भवाद्या रुद्राश्च शक्रप्रमुखाश्च देवाः जीवन्ति सर्वा अपि शक्तयस्ताः प्रभुत्वमाप्ताः परमायुषस्ते लिले कनिटिले विधिर्ममलिपिम् विसृजान्तरम् त्वया विलिखितव्यमे तदति तत्पल प्राप्तये तदन्तरतले स्फुटम् कमलवासिनि श्रीरिमाम् समर्पया समुद्रिकाम् सकलभाग्यसंसूचिकाम् तदिदम् तिमिरम् फाले स्फुटम् कमलवासिनी श्रियम् समुद्रजे देहि सर्वसौभाग्य सूचिकाम् कलया ते यता देवि जीवन्ति स चराचराः तता सम्पत्करी लक्ष्मिः सर्वदा सम्प्रसीद मे यता विष्णुर्द्रुवे नित्यम् स्वकलाम् सन्न्यवेशयत् ततैव स्वकलाम् लक्ष्मीम् मयि सम्यक् समर्पय सर्वसौख्यप्रदेविी भक्तानामवयप्रदे अचलाम् कुरु यत्नेन कलाम् मयि निवेशिताम् मुदस्तामत्पाले मत्पाले परमपद लक्ष्मीस्फुटकला सदा वै कुण्टश्रीनिवासतु कला मेनयनयोः वसे सत्ये लोके मम वचसि लक्ष्मीर्वरकलाशियश्वे निवसतु करयोः तावन्नित्यम् ममाङ्गेशो क्षीराब्धौ शे कलावसेत् सूर्यचन्द्र मासौ यावद्ध्याव लक्ष्मीपतिष्य सर्वमङ्गल सम्पूर्णा सर्वैश्वर्य समन्विताम् आद्यादिशि महालक्ष्मीस्त्वत्कला तिष्ठतु अज्ञानतिमिरम् हन्तुम् शुद्ध ज्ञान प्रकाशिका सर्वैश्वर्य प्रदामेस्तु त्वत्कला संस्थिता अलक्ष्मीम् हरतु क्षिप्रम् तमः सूर्य प्रभायता वितनोतु मम शेयस्त्वत्कला मयि संस्थित ऐश्वर्य दीयते अहम् तस्मात् कृतार्थोऽस्मिन् पात्रमस्मि स्थितेस्तव भवदा वेश भाग्यवान्मसि भार्गवी तुत्प्रसादोत् लोकमातर्नमोऽस्तु ते पुनासि माम् त्वम् कलैव यस्मादतः समागच्छ ममाग्रतस्त्वम् परम् पदम् शीर्भव सुप्रसन्ना मय्यच्युतेन प्रविशादि लक्ष्मीः श्री लक्ष्मी शीघ्रमागच्छ मामगतः नारायणेन सह मा कृपा दृष्टावलोकया लक्ष्मीस्त्वम् ममागच्छ सन्निधिम् वासुदेवेन सहिता प्रसीद वरदा भव श्वेतद्वीपस्थिते लक्ष्मीः शीघ्रमागच्छ सूरुते विष्णुना सहिते देवी जगन्मातः प्रसीद मे क्षीराम्बुदि लक्ष्मी समागच्छ समागच्च समाधवे त्वत्कृपा दृष्टिसुदया सततम् मा विलोकय रत्नगर्भस्थिते लक्ष्मीः परिपूर्ण हिरण्मयी സമാഗച്ച സമാഗച്ചാസ്തിു പുരോ മിരാ മഹാക്നിശ്ചാ നിലേ പ്രസന്മലേ ദേ പ്രസന്നഹൃദയാധരെ ശ്രീ മഹാഭൂത്തെ ത്വദസ്തം മഹാനധി ശീഘ്ര മുധൃ പുറത്തു പ്രദർശയ സമർപ്പ വസുന്ദ്രേ ശ്രീ വസു വസുുദോ ഗ്രിപയ त्वत्कुक्षिगत सर्वस्वम् शीघ्रमे सम्प्रदर्शय विष्णुप्रिये रत्नगर्भे समस्तफलदे शिवे त्वद्गर्भगत हे माद्रीन् सम्प्रदर्शय दर्शय रसातलगते लक्ष्मी शीघ्रमागच्छ मे पुरः न जाने परमम् रूपम् मातर्मे सम्प्रदर्शय आविर्भव मनोवेग शीघ्रमागच्छ मे पुरः मा वत्सवैषरी त्यक्त्वा माम् देवी शीघ्रम् समागच्छ धरणी गर्भसंस्थिते मा तत्त्ववृत्त्यभृत्योऽहम् मृगये त्वाम् कुतूहलात् उत्तिष्ठ जागृहि त्वम् मा समुत्तिष्ठ सुजागृहि अक्षह्यान्नेम कलशा सुवर्णेन सुपूरिताम् निक्षेपान्मे समाकृष्या समुद्धृत्य ममाग्रतः समुन्नता न भूत्वा समादेहितरान्तरात् मत्सन्निधिम् समागत्य मदाहित कृपारसात् प्रसीद शेयसाम् दोग्री लक्ष्मीर्मे नयनाग्रतः अत्रोपविश्य लक्ष्मिस्त्वम् स्थिरा भव सरण्मयीम् सुस्थिरा भव सम्प्रीत्या प्रसीद वरदा भव आनीयातुम् तता देवी निदीन्मे सम्प्रदर्शय अध्यक्षणेन सहसा दत्त्वा संरक्षमाम् सदा मयि तिष्ट तता नित्यम् यतेन्द्रादिश्रुतिष्ठसि अवयम् कुरु मे देवी महालक्ष्मीर्नमोऽस्तु ते समागच्छ महालक्ष्मिः शुद्धजामो नदप्रदे प्रसीद पुरतस्तित्वा प्रणतम् माविलोकय लक्ष्मीर्भुवम् गता भासि यत्र यत्र हिरण्मयी तत्र तत्र स्थिता त्वम् मे तव रूप प्रदर्शय फलद्भाग्योदये लक्ष्मिः समस्तपुरवासिनी प्रसीद मे महालक्ष्मिः परिपूर्णमनोरथे क्रीडन्ति बहुधा भूमौ परिपूर्ण हिरण्मयि मम मूर्लिनि ते हस्तमविलम्बि तर्पय सर्वेषु नगरेषु समास्तिते वैभवैर्विविधैर्युक्ता समागच्छ बलान्विते समागच्छ समागच्छ ममाग्रे भव सुस्थिरा करुणा रसनिष्येन्द्रे नेत्रद्वयविलासिनि सन्निदत्स्वा महालक्ष्मीस्त्वत्पाणिम् मम मस्तके करुणा सुदया मातुमिविषिञ्च स्थिरीकुरु सर्वराजगृहे लक्ष्मी समागच्छ मुधान्विते तित्वाशु परतो मेद्या प्रसादेन वयम् कुरु सादरम् मस्तके हस्तम् ममम् त्वम् कृपयार्पय सर्वराजगृहे लक्ष्मीस्त्वत्कला मयि तिष्ठतु आध्यादिशि महालक्ष्मिर्विष्णुवामाङ्क संस्थिते प्रत्यक्षम् कुरु मे रूपम् रक्ष माम् शरणागतम् प्रसीद मे महालक्ष्मिः महाशिवे, शिवे अचला भव सम्प्रीत्या सुस्थिरा भव मद्गृहे यावत्तिष्ठन्ति वेदाश्चा यावत्त्वम् नाम् न तिष्ठति यावद्विष्णुश्च यावत्त्वम् तावत् कुरु कृपा मयि शुक्ले वर्धते सा दिने दिने तथा दयाते मय्येव वर्धतामविवर्धताम्

विज्ञानवृद्धिम् हृदये कुरुषीः सौभाग्यवृद्धिम् कुरु मे गृहेशीः दयासु वृष्टिम् कुरुताम् मयिषीः सुवर्णवृष्टिम् कुरु मे गृहेशीः विज्ञानवृद्धिम् हृदये कुरुषीः सौभाग्यवृद्धिम् कुरु मे गृहेशीः दयासु वृष्टिम् कुरुताम् मयिषीः सुवर्णवृष्टिम् कुरु मे गृहेश्रीः विज्ञानवृद्धिम् हृदये कुरु श्रीः सौभाग्यवृद्धिम् कुरु मे गृहे श्रीः दयासु वृष्टिम् कुरुताम् मयि श्रीः सुवर्णवृष्टिम् कुरु, कुरु मे गृहे श्रीः नामाम् त्याजेता शीतकल्पवल्ली सद्भक्तचिन्तामणिकामधेनो विश्वस्य मातर्भवसु प्रसन्ना गुहाकलत्रेषु च पुत्रवर्गे आद्यादिमाये त्वमजा त्वमेव साकार निराकृतिस्त्वम् त्वया दृताप्श्च बवाण्ड कोशाश्चित्रम् चरितम् तव देवि विष्णोः ब्रह्म रुद्रादयो देवा वेदाश्चापि न शुक्नयः महिमानम् तव कोतुम् मन्दोहम् शुक्नयाम् कतम् अम्ब त्वद्वत्सवाक्यानि सूक्त सूक्तानि यानि च तानि स्वीकुरु सर्वज्ञे दयालुत्वेन साधनम् भवतीम् शरणम् गत्वा कृतात्यस्यो पुरातनाः इति सञ्चित्य मानसा त्वामहम् शरणम् व्रजे अनन्त नित्यसुखिनत्वद्भक्तत्वत्परायणाः इति वेद प्रमाणाब्धिदेवी त्वाम् शरणम् व्रजे तव प्रतिज्ञामुद्भक्ता नश्यन्त्येतपि क्वचित् इति सञ्चित्य सञ्चिन्त्य प्राणाः सन्धारयाम्यहम् तदधीनस्त्वहम् मातस्त्वत्कृपा मयि विद्यते यावत्सम्पूर्ण कामः स्यात् तावद्देहि दयाधनम् क्षणमात्रम् न शक्नोमि जीवितम् त्वत्कृपा विना न जीवन्तीह जलजाजलम् त्वक्ता जलग्रहाः यता हि प्रस्नुतस्तनि वत्समम् त्वरितमागत्य वत्सलाम् यदि स्याम् तव पुत्रोऽहम् मा तत्त्वम् यदि ममाकी दयापयोधरस्तन्यासुदाविरविशम् च माम् मृग्यो नागुणलेशोऽपि मयि दोषैकमन्दिरे पांसूनाम् वृष्टिबिन्दूनाम् दोषाणाम् च न मे मितिः पापीनामहमे व्याघ्रो दयालूनाम् त्वमग्रिणीः दयनीयो मदन्योऽस्ति तव कोत्र जगत्त्रये विदीन विधीनाहम् न स्पृष्टश्चेन्यस्या तव दयालुता आमयोवाना स्पृष्टश्चेदौषधस्य वृतोदयः कृपा मदग्रजा किम् ते त्वहम् किम् मा तदग्रजः विचार्य देहि मे वित्तम् तव देहि दयाधनम् माता पिता त्वम् त्वमेव അന്യം നേ ജഗതേക്കാ ത്വമേവി സത്യം മാതാപിതാ ദ്ഗുരുസദ്ഗതി സഞ്ജീവനഹേതുഭൂത അന്യം നേ ജഗതേക്കാ ത്വമേവി സത്യം മാതാപിതീസ്വമേ സഞ്ജീവനഹേതുഭൂത अन्यम् नामन्ये जगदेकनाथे त्वमेव सर्वम् मम देवि सत्यम् ओ मातापितात्वं त्वम् गुरुसद्गतिश्रीस्त्वमेव सञ्जीवनहेतुभूता अन्यम् नामन्ये जगदेकनाथे त्वमेव सर्वम् मम देवि सत्यम् आद्यादिलक्ष्मिर्भवसु प्रसन्न विशुद्ध विज्ञानसुखैकदोग्ध्री अज्ञानहन्त्री त्रिगुणातिरिक्ता प्रज्ञाननेत्री भव सुप्रसन्न अशेष वाग्जाड्यमालमलापहारिणी नवम् नवम् ममैव जिप्राज्ञसुरङ्गनर्तकी भव प्रसन्ना वदने च मेषीः समस्त समस्तसम्पत्सु विराजमान समस्तेजश्च य वासमान विष्णुप्रियेतुम् भवदीप्यमाना मे वदने प्रसन्ना सर्वप्रदर्शे सकलार्तदेतुम् प्रभा सुलावण्यदया प्रदोऽ सुवर्णदेतुम् सुमुखी भवशी हिरण्मयी मे नयने प्रसन्ना सर्वार्तदा सर्व जगत्प्रसूतिः सर्वेश्वरि सर्वभयापहन्त्री सर्वोन्नता त्वम् सुमुखीभवश्रीहिरण्मयी मे नयने प्रसन्न समस्त विघ्नौग विनाशकारिणी समस्त भक्तोद्धरणे द्विचक्षण अनन्त सौभाग्यसुखप्रदायिनी हिरण्मयी मे नयने प्रसन्न देवि प्रसीदय दयनीयतमयाय मह्यम् देवादिनाथ भव देवगणाभिवन्दे मातस्ततै भव सन्निहिता दृशोर्मे पत्या समम् मम भव सुप्रसन्ना मावत्स वत्स वैरभयदानकरोऽर्पितस्ते मौलम् ममीति मयि दीनदयानुकम्पे मातः समर्पयमुदा करुणा कटाक्षम् माङ्गल्य न सृजुम् जन्म मातः कटाक्षै कामदुक्तव मनस्तु करः सुरतरः सदा नवनिधिस्त्वमेवेन्धिरे भवेत्तव दयारसो मम रसायनम् चाह्नम् मुकम् तव कलाविधिर्विविध यता रसः स्पर्शनतयोसोऽपि सुवर्णता तता ते कटाक्षसंस्पर्श नतो जनानामङ्गानपि मङ्गलत्वम् देहेति नास्तीति वचः प्रवेशाद्भीतो रमे त्वाम् शरणम् प्रपन्नः अतः सदास्मिन्नवयप्रदात्वम् सहैव पत्या मयि सन्निदेहे कल्पद्रुमेण मणिना सहिता शीस्ते कलामयि रसेन रसायनेन आस्ताम् यतो मम चक्रुक्कर पाणिपादा स्पृष्टा सुवर्णवपुषः स्थिर जङ्गमा स्यूः आध्यादिविष्णुस्तिर पत्नी त्वमम्बपत्या मयि सन्निधेः आद्यादि लक्ष्मिस्त्वदनुग्रहेण पदे पदे मे निदर्शनम् स्यात् आध्यादिलक्ष्मी हृदयम् पटेद्यः स राज्य तनोति महादरिद्रोऽपि भवेद्धनाड्यस्तदन्वये श्रीस्थिरताम् प्रयाति यस्या स्मरणमात्रेणा तुष्टा स्यादिष्णुवल्लभ तस्याभीष्टम् ददात्याशोतम् पालयति पुत्रवत् इदम् रहस्यम् हृदयम् सर्वकामफलप्रदम् जपम् पञ्च सहस्रम् तो पुरश्चरणमुच्यते त्रिकालमेककालम् का वानरो भक्तिसमन्वितः यः पडे शृणुयाद्वापि स याति परमांशियम् महालक्ष्मिम् समुद्दिश्य निशि भार्गववासरे इदम् श्रीहृदयम् जप्त्वा पञ्चवारम् धनी भवेत् अनेन हृदयेन्नानम् गर्भिण्य अभिमन्त्रितम् ददाति तत्कुले पुत्रो जायते श्रीपतिः स्वयम् नरेण वातवा नार्या मन्त्रिते जले पीते च तद्वंशे मन्दभाग्यो न जायते या अश्विने मासे च शुक्लपक्षे रमोत्सवे सन्निहितैकभक्त्या पटे ततैकोत्तरवार वृद्ध्या लभे सुवर्णमयीम् सुवृष्टिम् य एक भक्तोऽनहमेकवश्यम् विशुद्ध्यति सप्तति वार जापि समन्ध भाग्योऽपि रमाकटाक्षद्भवे सहस्राक्ष शताधिक श्रीः हरिदास दास्यम् प्रसन्न मन्त्रात्र दृढैकनिष्ठाम् गुरो स्मृतिम् निर्मल बोध बुद्धिम् प्रदीहि मे मातः परमम् पद श्रीः पृथ्वीपतित्वम् पुरुषोत्तमत्वम् विभूति वा सम् विविदार्थसिद्धिम् सम्पूर्णकीर्तिम् बहुवर्ष भोगम् प्रदेहि मे देवि पुनः पुनस्त्वम् वादार्थसिद्धिम् बहुलोकवश्यम् वयस्तिरत्वम् लनासु भोगम् पौत्रादिलिप्धिम् सकलार्थसिद्धिम् प्रदेहि मे भार्गविजन्म जन्मनि സുവർണവൃത്തിധാനവൃദ്ധിം കൂരു മേ ഗൃീ കണവൃദ്ധി കൂരു മേ ഗൃീ വിഭൂതിവൃദ്ധി കൂരു മേ ഗൃീ സണവൃഷ്ടി കൂ ഗ്രീസുധാന്വൃദ്ധിം കൂരു മേ ഗൃഹേശീ കണവൃദ്ധിം കൂരു മേ ഗൃഹേശീ വിഭൂതിവൃദ്ധിം കൂരു മേ ഗൃഹേഷിം കൂടു മേ ഗൃഹേശീസുധാന്യവൃദ്ധിം കൂരു മേ ഗൃഹേശീ कल्याणवृद्धिम् कुरु मे गृहे श्रीः विभूतिवृद्धिम् कुरु मे गृहे श्रीः ज्याये लक्ष्मिम् प्रहसितमुखिम् कोटिबालार्कभासाम् विद्युद्वर्णाम् बरवरदराम् भूषाणाढ्याम् सुशोभाम् बीजापूरम् सरसिजयुगम् बिभ्रतिम् स्वर्णपात्रम् भर्त्रायुक्तम् मुहरभयदाम् मह्यमप्यच्युतः गोह्यातिगोह्यगोत्रीत्वम् गुष्या गृहाणस्पृतम् जपम् सिद्धिर्भवतु मे देवे त्वत्प्रसादन्मयि स्थित इति अथर्वणरहस्ये लक्ष्मीहृदयस्तोत्रम् सम्पूर्णम् ओ ह्रीम् पराशक्त्यै नमः ॐ ह्रीम् पराशक्त्यै नमः ॐ ह्रीं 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 पराशक्त्यै नमः अथ श्रीनारायणहृदयस्तोत्रम् श्रीमहागणपतये नमः अस्य श्रीनारायणहृदयस्तोत्रमहामन्त्रस्य भगवान्दृषिः अनुष्टुप्चन्दः अन्त्यायस्त्रिष्टुप्चन्दः श्रीलक्ष्मीनारायणो देवता ह्रां बीजम् ह्रीम् शक्तिः ह्रूम् कीलकम् श्रीलक्ष्मीनारायणप्रसादसिद्ध्यर्थे जपे विनियोगः ओम् नमो नारायणाय ध्यानम् उद्ध्यद्वास्वः समावासस्थिदानन्दैकदेहवान् शङ्कचक्रगदा पद्मधरो ध्यायेयमीश्वरः लक्ष्मीदराभ्याम् सन्तुष्ट समूर्तिगणमध्यगः ब्रह्म वायुशिवा हीशा देवैश्चक्रादिकैरपि सेव्यमानोऽधिकम् भक्त्या नित्यम् निःशेष भक्तिमान् उद्यदादित्य सङ्काशाम् पीतवास समुच्चतम् चतुर्भुजम् विशालाक्षम् ध्याये लक्ष्मीपतिम् हरिम् मूलमन्त्रम् यताशक्ति जपित्वा नारायण हृदयपारायणा कुर्या अत मूलाष्टकम् ओ भ्राम्बीजम् ह्रीम् शक्तिः ह्रूम् कीलकम् श्रीलक्ष्मीनारायणप्रसादसिद्ध्यर्थे मूलाष्टकः स्तोत्रजपे कुर्यात् ओ श्रीमन्नारायणो ज्योतिरात्मा नारायणः परः नारायणः परम् ब्रह्म नारायण नमोऽस्तु ते नारायण परो देवो दाता नारायण परः नारायण परो ध्याता नारायण नमोस्तुते ते नारायणः धाम ध्यानम् नारायण परः नारायण परो धर्मो नारायण नमोऽस्तु ते नारायणः परो वैद्यो विद्या नारायण परः विश्वम् नारायणः साक्षारायण नारायन नमोऽस्तु ते नारायणाद्वितीर्जातो जातो नारायणाश्चि जातो नारायणादिन्द्रो नारायण नमोऽस्तु ते रविर्नारायणस्तेजश्चन्द्रो नारायणो महान् वह्नि नारायणः साक्षारायण नमोऽस्तु ते नारायणः उपास्य स्याद्गुरु नारायणः परः नारायणः परो भूतो नारायण नमोऽस्तु ते नारायणः पलम् मुख्यम् सिद्धिर्नारायणः सुखम् सेव्यो नारायण शुद्धो नारायण नमोऽस्तु ते नारायण त्वमेवासीदहराके हृदि स्थितः प्रेरः प्रेर्यमाणानाम् त्वया प्रेरितमानसः त्वदाज्ञाम् शिरस धृत्वा जपामि जनपावनम् नानोपासानमार्गाणाम् भावकृद्भावबोधकः भावात्कृद्भावातीतो भवसौख्यप्रदो सौख्यप्रदो भव त्वन्मया मोहितम् विश्वम् तवैव परिकल्पतम् त्वदिष्टानमात्रेणा सैव सर्वार्थकारिणी त्वमेव ताम् पुरस्कृत्या मम कामः समर्पय न मे त्वदन्यस्त्रातास्ति त्वदन्यम् न हि दैवतम् त्वदन्यम् न हि जानामि पालकम् पुण्यरूपकम् यावत्सांसारिको भावो मनस्तो भावनात्मकः तावत्सिद्धिर्भवे सद्यः सर्वदा सर्वदा विभो मे व्याघ्रो दयालूनोम् त्वमग्निः दयनीयो मदन्योऽस्ती तव कोत्र जगत्त्रयेम् त्वयाप्यहम् न स्पृष्टश्चेऽन्यस्यात्यव दयालुत आमयो नैव स्पृष्टश्चेदौषधस्य वृतोदयः पापसङ्गः परिक्रान्तः पापात्मा पापरूपदृक् त्वदन्यः पा जगतीतले त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या द्रविडम् त्वमेव त्वमेव सर्वम् मम देव देव प्रार्थना दशकम् चैव मूलास्तकमतापि वा यः पडे शृणुया नित्यम् तस्य स्थिरा भवेत् नारायणस्य हृदयम् सर्वाभिष्टबलप्रदम् लक्ष्मीहृदयकम् स्तोत्रम् यदि चैतद्विना कृतः तत्सर्वम् निष्फलम् प्रोक्तम् लक्ष्मीक्रुध्यति सर्वदा एतत्सङ्कलितम् स्तोत्रम् सर्वाभिष्टबलप्रदम् लक्ष्मीहृदयकम् चैव तथा नारायणात्मकम् जपेत् सङ्कलीकृत्या सर्वान् कामनवाप्नुयात् नारायणस्य माधौ जप्त्वा ततः परम् लक्ष्मीहृदयकम् स्तोत्रम् जपेन्नारायणम् पुनः पुनर्नारायण जप्त्वा पुनर्लक्ष्मीहृदम् जपेत् एवम् मध्ये द्विवारेणा जपेत् सङ्कलितम् हि तत् लक्ष्मीहृदयकम् स्तोत्रम् सर्वकामप्रकाशितम् तद्वज्जपादिकम् कुर्यादेतत् सङ्कलितम् शुभम् सर्वान् कामनवाप्नोति ह्यादिव्यादिभयम् हरेत् गोप्यमेतत् सदा कुर्यन्नः सर्व तत्र प्रकाशयेत् इति गुह्यतम् शास्त्रम् प्राप्तम् ब्रह्मादिकैपुर तस्मात् सर्वप्रयेत्ना गोपयेत्साधयेत्सुदीः यत्रैतत् पुस्तकम् तिष्ठे लक्ष्मी नारायणात्मकम् भूतपैशा च वेतालाभयम् तत्र न जायते लक्ष्मीहृदयकम् प्रोक्तम् विदीनाः साधयेत्सु दीः भृगुवारे च रात्रौ चापूचयेत् पुस्तकद्वयम् सर्वदा सर्वदा नित्यम् साधयेत् दीः गोपनात् साधनाल्लोके धन्यो भवति निश्चितम् इत्यतर्वणरहस्ये उत्तरभागे नारायणहृदयस्तोत्रम् सम्पूर्णम् ओम् नमो नारायणाय ಕಾಯೇನ ವಾಚಾ ಮನಸೆಂದಯ ವಾ ಪ್ರಕೃತೆ ಸ್ವಭಾವ ಕರೋಮಿ ಯ ಸಕಲಂ ಪರಸ್ಮೈ ನಾರಾಯಣ ಇ ಸಮರ್ಪಯಾಮಿ ಹರಿ ಓಂ ತತ್ಸತು ಕೃಷ್ಣಾರ್ಪಣಮಸ್ತು ಈಗ ಮಹಾಲಕ್ಷ್ಮಿಗೆ ಪ್ರಾರ್ಥನೆಯನ್ನ ಸಲ್ಲಿಸೋಣ ಈ ಪ್ರಾರ್ಥನೆ ವಿಶೇಷವಾಗಿ ಶ್ರೀಸೂಕ್ತದಲ್ಲಿರ್ತಕ್ಕಂಥದ್ದು ಇಲ್ಲಿ ಋಷಿ ಜಗನ್ಮಾತೆಗೆ ಎಲ್ಲವನ್ನ ಕೇಳ್ಕೊಡ್ತಾನೆ ಪುತ್ರ ಪೌತ್ರ ಧನ ಧಾನ್ಯ ಹಸ್ತ ಹಸ್ತ ಶಿವ ರಥ ಎಲ್ಲವನ್ನು ಕೊಡು ಅಂತ ನಾವು ಕೂಡ ತಾಯಿಯನ್ನಲ್ಲದೆ ಇನ್ಯಾರನ್ನು ಪ್ರಾರ್ಥನೆ ಮಾಡ್ಕೊಳಕ್ಕಾಗತ್ತೆ ಅವಳನ್ನೇ ಅಮ್ಮ ನನಗೆ ಅದು ಬೇಕು ಇದು ಬೇಕು ತಪ್ಪೇನಿಲ್ಲ ತಾಯಿಯನ್ನಲ್ಲೇ ಇನ್ಯಾರನ್ನು ಕೇಳೋಕ್ಕಾಗತ್ತೆ ಮನೆ ಕೊಡು ಒಂದು ಕಾರ್ ಕೊಡು ಇವತ್ತಿಗೆ ಬೇಕಂತೆ ಎಲ್ಲವನ್ನೂ ಕೇಳ್ಕೊಡೋದು ಪುತ್ರವನ್ನು ಕೊಡು ಆಯುಷ್ಯ ಆರೋಗ್ಯವನ್ನು ಕೊಡು ಎಲ್ಲವನ್ನು ತಾಯಿಯನ್ನು ಕೇಳ್ಕೋಬೇಕಲ್ವೇ ಇಲ್ಲಿ ಋಷಿ ಹೇಳಿರ್ತಕ್ಕಂಥ ಪ್ರಾರ್ಥನೆಯನ್ನು ನಾವು ಕೇಳ್ತಾ ಕೇಳ್ತಾ शीषुक्तदी प्रार्थनयन कैमुगुलु प्रार्थनयेन माकोता केकोता होगो पद्मानने पद्मवूरु पद्माक्षी पद्मसंभवे, त्वम्मा भजस्व पद्माक्षी येन लभाम्यहं। लवाम्यहम् अश्वदायी गोधायि महाधने धनम् मे जुषताम् देवी सर्वकामाश्च देहि मे पद्मानने पद्म विपद्म पत्रे पद्मप्रिये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोऽनुकूले तत्पाद मयि सन्निधत्स्वाम् पुत्र पौत्र धनम् धान्यम् हस्तश्वाधिगवेरतम् प्रजानाम् भवसि नाता आयुष्मन्तम् करोतु माम् धनमग्निर्धनर्वायुर्धनम् सूर्यो वसुः धनमिन्द्रो बृहस्पतिर्वरुणम् धनमश्नुते वैनतेय वैन तेय सोमम् पिब सोमम् पिबतु वृत्रः सोमम् धनस्य सोमिनो मह्यम् ददातु सोमिनी न क्रोधो न च मात्सर्यम् न लोभो न भवन्ति कृत पुण्यानाम् भक्तानाम् शिशु उक्तम् जपेत्सदा वर्षन्तु तेऽपि भावनि दिवो विद्युतः ರೋಹಂತ ಸರ್ವೀಜಾನ್ಯವ ಬ್ರಹ್ಮ ಯಾಸಾ ಯಾ ಸಾ ಪದ್ಮಾಸನಸ್ತ ವಿಪುಲ ಕಟಿತಟಿ ಪದ್ಮಪತ್ರಾಯಿ ಗಂಭೀರಾವರ್ ಗಂಭೀರಾವರ್ತನಾ ಶುಭ್ರವಸ್ತ್ರೋತ್ತರೀಯ ಇಷ್ಟ ಕೇಳ್ಕೊಂಡಂತ ಋಷಿಗೆ ಆಗ ನಾನು ಇಷ್ಟೆಲ್ಲ ಕೇಳ್ಕೊಂಡಲ್ಲ ಇದ್ರ ಬದಲು ಒಂದೇ ಒಂದನ್ನ ಕೇಳ್ಕೊಂಡಿದ್ರೆ ಸಾಕಾಗಿತ್ತು ಏನಪ್ಪಾ ಅಂದ್ರೆ ತಾಯಿ ಜಗನ್ಮಾತೆ ಮಹಾಲಕ್ಷ್ಮಿ ಯಾವಾಗಲೂ ಕೂಡ ನೀನು ಆ ಒಂದು ಮಂಗಳ ರೂಪದಲ್ಲಿ ನನ್ನ ಮನೆಯಲ್ಲೇ ಸರ್ವ ಮಾಂಗಲ್ಯಾಗಿ ನನ್ನ ಮನೆಯಲ್ಲೇ ಇದ್ಬಿಡಮ್ಮ ಅಂತ ಯಾಕೆ ಯಾಕೆಂತ ಹೇಳಿದ್ರೆ ಹಾಗೆ ತಾಯಿನೇ ನನ್ನ ಇದ್ದ ಮೇಲೆ ಇನ್ ಕೇಳ್ಕೊಳ್ಳೋದೇನಿರುತ್ತೆ ಅದನ್ನ ನಾನು ಹೇಳ್ತಿದ್ದೀನಿ ಲಕ್ಷ್ಮೀಂ ದಿವ್ಯೈ ಗಜೇಂದ್ರೈ ಮಣಿಗಣ ಖಚಿತೈ ಸ್ನಾಪಿತ ಹೇಮಕುಂಭೈ ನಿತ್ಯಂ ಸಾ ಪದ್ಮಹಸ್ತ ಮಮ ವಸತು ಗೃಹೇ ಸರ್ವ ನಿನ್ನ ಬಾಯಲ್ಲಿ ನಾನು ಹೇಳಿಸ್ಬೇಕು ಅಂತ ಬಹಳ ಆಸೆ ನೀನು ಹೇಳು ಕೈ ಮುಕ್ಕೊಂಡು ತಾಯಿಯನ್ನ ಪ್ರಾರ್ಥನೆ ಮಾಡ್ಕೋತ ಅಮ್ಮ ನನ್ನ ಮನೆಯಲ್ಲಿ ಮಮ ವಸತು ಗೃಹೇ ಸರ್ವ ನನ್ನ ಮನೆಯಲ್ಲಿ ಸರ್ವಮಂಗಲ್ಯುಕ್ತವಾಗಿ ನೀನಿದ್ಬಿಡಮ್ಮ ಅಂತ ಹೇಳಿ ಕೈ ಮುಕ್ಕೊಂಡು ಕೇಳ್ಕೋ ನಾನು ಹೇಳ್ಕೊಡ್ತೀನಿ ಹೇಳ್ತಾ ಹೋಗೋ ಲಕ್ಷ್ಮೀ ದಿವ್ಯೈ गजेंद्रै, मणिगण कचितै स्थापित हेमकुम्भैर् नित्यं सा पद्महस्ता मम वसतु गृहे मम वसतु गृहे मम वसतु गृहे सर्वमाङ्गल्ययुक्ताम् ಹಾಗಾದರೆ ಈಗಿಲ್ಲಿ ಆ ಮಹಾಲಕ್ಷ್ಮಿ ಲಕ್ಷ್ಮೀಂ ಕ್ಷೀರಸಮುದ್ರ ರಾಜ ತನಯಾಂ ದಾಮೇಶ್ವರೀ ದಾಸೀಭೂತ ದೇವ ವನಿತಾಂ ಲೋಕೈಕ ದೀಪಾಂಕುರಾಂ ಶ್ರೀಮನ್ಮಂದ ಕಟಾಕ್ಷಲಬ್ಧ ವಿಭವ ಬ್ರಹ್ಮೇಂದ್ರ ಗಂಗಾಧರಾಂ ತ್ರೈಲೋಕ್ಯ ಕುಟುಂಬಿನೀಂ ಸರಸಿ ಜಾ ಮುಕುಂದ ಪ್ರಿಯಾಂ ಮಹಾಲಕ್ಷ್ಮಿಯನ್ನ ನನ್ಮನೆ ಭಗವಂತ ಕರಿತಾ ಇದ್ದೀನಲ್ಲ ಮನೇಲೆ ಇದ್ವಿಡು ಅಂತ ಹೇಳ್ತಿದ್ದೀನಲ್ಲ यु आलक्ष्मी सिद्धलक्ष्मीर्मोक्ष जयलक्ष्मी सरस्वती श्रीलक्ष्मीर्वरलक्ष्मीश्चा प्रसन्ना भव सर्वदा वराङ्कुशौ पाशमबीति मुद्राम् करैव हन्तीम् कमलासनस्ताम् बालार्ककोटि प्रतिभातृणेत्राम् भजेहमाद्याम् जगदीश्वरीम् त्वाम् इति ननु जते जते हेळु सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्रयम्बके देवी नारायणि नमोऽस्तु ते सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्रयम्बके देवी नारायणि नमोऽस्तु ते सर्वमङ्गल शिवे सर्वार्थसाधके शरण्ये त्रयम्बके देवि नारायणि नमोऽस्तु ते जय नारायणि नमोऽस्तु ते ॐ सर्वंशी जगदम्बार्पणमस्तु अम्मा मम अम अम अम्मा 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 अम्मा